श्रीगुरुभ्यो नमः। हरिः ओम। श्लोकाध्ययनम् इत्यस्यां मालिकायाम् अद्यतनश्लोकः अत्र वर्तते। कराग्रे वर्तते लक्ष्मीः, करमध्ये सरस्वती, करमूले स्थिता गौरी, प्रभाते करदर्शनम्। अस्य श्लोकस्य पदच्छेदः एवं भवेत्। कराग्रे, कर अग्रे दीर्घसन्धिः, वर्तते लक्ष्मीः, करमध्ये सरस्वती, करमूले स्थिता गौरी, प्रभाते करदर्शनम्। एतस्य श्लोकस्य अन्वयः एवं भवेत्। कराग्रे लक्ष्मीः वर्तते, करमध्ये सरस्वती वर्तते इति पदस्य अध्याहार्यः कर्तव्यः। करमूले गौरी स्थिता, प्रभाते करदर्शनं करणीयम् अथवा श्रेष्ठम् इति स्वीकर्तव्यः। भावार्थं पश्यामः किञ्चित्। प्रभातसमये करदर्शनम् अत्यन्तं श्रेष्ठकरम् इति ज्ञानिनः वदन्ति। नाम प्रभातसमये अस्माकं मनः प्रफुल्लितं भवति चेत् आदिनं सम्पूर्णं दिनं वयम् अत्यन्त उत्सुकतया कार्यं कर्तुं प्रभवामः। तदर्थं प्रातःकाले देवतास्मरणं कर्तव्यम् इति प्राज्ञाः ज्येष्ठाः वदन्ति। देवता दर्शनार्थं कुत्र गच्छामः? कुत्रापि मास्तु, अस्माकं हस्ते एव देवताः भवन्ति। कथं? कराग्रे लक्ष्मीः वर्तते, करस्य अग्रे भागे लक्ष्मीः वर्तते, अन्तिमे भागे संपदः अधिदेवता लक्ष्मीः वर्तते। पुनश्च करस्य मध्यभागे सरस्वती विद्याधिदेवता सरस्वती शारदा वर्तते अस्ति। करस्य आरंभभागे मूलभागे पार्वती गौरी शक्तिमाता स्थिता। अतः एतासां त्रिविधानां शक्तीनाम् आवश्यकता अस्माकं सम्पूर्णे दिने भवत्येव। अतः तासां देवतानां स्मरणं करवाम इति धिया प्रभाते करं दृष्ट्वा एतासां शक्तीनां स्मरणं कुर्मः। अयं श्लोकः अनुष्टुप् छन्दसि विद्यते। पुनः गायामः श्लोकम्। कराग्रे वर्तते लक्ष्मीः, करमध्ये सरस्वती, करमूले स्थिता गौरी, प्रभाते करदर्शनम्। एतस्य श्लोकस्य वाचनाभ्यासं कुर्वन्तु, कण्ठपाठं च कुर्वन्तु। शुभमस्तु। धन्यवादः।